बाहुराजन्यकृतः ओरोततस्य गद्वैस्सह बभ्यागं सोत्रो अजायत इन्द्रभावनसो जातः चक्षो सूर्यो अजायत मुखागिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं श्रेष्णोद्यौ समवर्तत बभ्याम्बो भिद्धिस्तोत्राद् तथा लोकागुम् अकल्पयन् वेदागवेदं वरुणं महान्तम् आदित्यबर्हं तपदस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा विबध्नि गतास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वां प्रतिजज्जदस्रः विद्वानमृतहि भवति नान्यपन्था अगनागविद्यते यज्ञेन यज्ञमगजन्त देवाः तानि सर्वाणि प्रथमां यादन् ते हदाहं भगिमानस्तजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्बोध पृथिव्येदता वित्तकर्मदत्तमवर्तदाति तस्य त्वत्ता विदधत्रोपमेति तत्पुरुडस्य वित्तमाजानमग्रे वेदागवेदं वरुणं महान्तम् आदित्यवर्णं तपदत्परस्तात् तदेवं विद्वानमृतहि भवति नान्यपन्था विद्यते गणाय प्रजापतिश्चरति गर्भे अन्धः अजायमानोपकृता विजायते तत्तदेधा परिजानन्ति मरीचीनां पदवित्तं दिवेदतः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचं ब्राह्मणं जनयन्तः देव अग्रे ततब्रुवन् यस्तैवं ब्राह्मणो विद्यात् असन्वते प्रेज्यते लक्ष्मे च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मरिषाण अमं मरिषाण सर्वं मरिषाण सहस्रशीर्षं देवं विद्वाट्टं विद्वदं भुव विद्वल्नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विद्वल्नारायणं हरिं विद्वभेवेदं वरुणस्तद्विश्वमुपजीवते पतिं विश्वस्याग्ने तदगुं शिवमच्युतं नारायणं महाज्ञेयं विद्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरोऽध्यादाध्यानं नारायणपरः यच्चगन्त्यज्जगत्सर्वं दृश्यते त्रोगते विवा अन्तर्भगित्यतत्सर्वं व्याप्य नारायणस्थितः अनन्तमं व्यजं कविगुं समुद्रेन्द्रं विद्वदं भुव पद्महोदप्रतीकातकं हृदयं जाप्यतो मुखम् अतो नित्याभिदस्यां देहाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति वित्तत्यागतनं महद कुन्तुलाभित्तुलं भक्त्यागोददण्डिभम् तस्यां दाशुतिलकं सोष्मं दत्मिल् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विद्वाट्निर्विद्वतो मुखः स्तोत्रभग्निपदं दिष्टं नागादपचर